નમસ્કાર વિદ્યાર્થી મિત્રો, સ્વાગત છે આપનું ગુજરાતી પાઠશાલામાં। આજે આપણે જોઈએ ધોરણ 7 સંસ્કૃત વિષયમાં પાઠ 4 હાસ્ય યોગ એનું સ્વ અધ્યયન પોથીનું સોલ્યુશન। પ્રશ્ન 1 આપેલો છે, નીચેના પરિચ્છેદનું સુંદર અક્ષરે લેખન કરો। ફકરો જોઈને લખવાનો છે। સરસ અક્ષરે। પછી વિકલ્પ આપેલા છે 1 एतत् यंत्रं क्रीणातु इति कः वदति, एमां आवशे ब आपणिकः। बीजु ग्राहकः वदति खाली जग्या यंत्रे ददातु, एमां आवशे क द्वे। 3 पिता पुत्रं कुत्र सहायतां करोति, अ गृहपाठ लेखने। 4 श्वान भयं न अनुभवतु इति कः वदति, एमां आवशे ब गृहस्वामी। 5 गृहम् आगत्य चोराः किं कुर्वन्ति, तो एमां आवशे अ वार्तालापम्। 6 धनगणनायाः वार्ता कुत्र आगमिष्यति, तो एमां आवशे वर्तमानपत्रे। 7 कः भार्यया सह भोजनं न करोति, शंभुनाथः। 3 નીચે આપેલા ગુજરાતી શબ્દો માટે યોગ્ય સંસ્કૃત શબ્દો લખો। દુકાનદાર આપણીક, બેંક વિત્તકોશ, દાંતનું ચોખ્ઠું કૃત્રિમ દંતાવલી, ટકા પ્રતિશતમ, કૂતરાનો ભય શ્વાન ભયમ, મહેમાન અતિથિ, રૂપિયા ધનમ, ખરીદવા લાયક ત્રણેય યોગ્યમ, પછી એટલે તદા જાણતો નથી ન જાનામી। પછી છે નીચે આપેલા શબ્દોના આધારે ખાલી જગ્યા પૂરો। 1 ભવાન ભાર્યયા સહ ભોજનમ ન કરોતિ। 2 एतत् यंत्रं क्रयणे योग्यम् अस्ति। 3 व्यर्थ श्रम मा करोतु। 4 गृहकार्ये बहवः दोषाः। 5 तर्हि कृपया द्वे यंत्रे ददातु। प्रश्न 5 से उदाहरण आधारे वाक्यो बनावो। 1 एतत् गीतं गान योग्यम् अस्ति। 2 एतत् गीतं श्रवण योग्यम् अस्ति। 3 एतत् आम्ररसं पान योग्यम् अस्ति। 4 एतत् प्रश्नं लेखन योग्यम् अस्ति। 5 एतत् उत्तरं पठन योग्यम् अस्ति। छठो प्रश्न उदाहरण आधारे क्रियापदमां फेरफार करी अने वाक्य लखवाना छे। खादति खादिष्यति खादिष्यामि, पठति तो थाय पठिष्यति अने पठिष्यामि, गच्छति गमिष्यति गमिष्यामि, वदति वदिष्यति वदिष्यामि, भवति भविष्यति भविष्यामि, कथयति कथयिष्यति कथिष्यामि। प्रश्न 7 नीचे आपेला वाक्योमां रेखांकित पदोना आधारे छे ए आपेला शब्दोनो उपयोग करी अन्य वाक्य बनावो। बालिका गीतम गायती आपेलुं छे, तो कौंसमां जे शब्द आपेला छे एनो उपयोग करी वाक्य बनाववानुं छे। बालिका श्लोकम गायति, बालिका भजनम गायति, बालिका मंत्रम गायति। बीजू श्वान भयम न अनुभवतु, तो एमां व्याघ्र भयम न अनुभवतु, कोरोना भयम न अनुभवतु, वैद्य भयम न अनुभवतु। व्यर्थ श्रम मा करोतु, तो एमां आवशे व्यर्थ शंका मा करोतु, व्यर्थ क्रयणम मा करोतु, व्यर्थ भ्रमणम मा करोतु। तत् यंत्रम क्रीणातु, तो दूरवाणी यंत्रम क्रीणातु, क्रीडनकम क्रीणातु, फलकम क्रीणातु। विद्यार्थी मित्रों, अहींया सोल्यूशन पूर्ण थाय छे। जो तमने विडियो पसंद आव्यो होय तो विडियोने लाइक करजो अने अमारी चेनल सब्सक्राइब करवानुं भूलता नहीं। विडियो जोवा बदल आभार।